यस्मरेत्पुण्डरीकाक्षम् सवाह्याभ्यन्तरश्रुतिः खरस्मृतः सर्वविपत्तितारिणि गुरुस्मृतः सर्ववृद्धिकारिणि अस्माकं सर्वेषां भगवत्भक्तानां करोनादिवैराणकृता सर्व द्वारा परिहार द्वारा मरण आदि भयंकर तर्थम सहेमस्थाईरे विजया भयायुरारोग्य ईश्वरया भे श्री भेदा वरमट्ठा श्री विश्वेश तीर्थ श्री पादानां नाम प्रेरणाय कर्तुमा कर्तुमन्यथा कर कर्तुम समर्थस्य श्री भारतीय रमण मुख्य प्राण श्री महाविष्णु अनुग्रह सिद्ध्यर्थं यथा शक्ति यथा मति भगवत भक्तैः साकं श्री विश्वेश तीर्थ श्री पादैः स्वप्न सूचिता श्री विष्णु सहस्रनाम स्तोत्र पारायण नाम त्रय मंत्र जपं च वयं सर्वे कुरु महा अनुज्ञां देहि ओम अस्य श्री विष्णु दिव्य सहस्रनाम स्तोत्र महामंत्रस्य भगवान् वेदयसऋषिः अनुष्टब् छन्दः श्रीविश्वरूपी श्रीमहाविष्णुरदेवता श्रीमहाविष्णुप्रसादसिद्धिरते पारायणे विनियोगः ॐ नमो भगवते वासुदेवाय ॐ विश्वाय नमः ॐ ॐ विश्वं विष्णुरवषत्कारो भूतभूय भवत्प्रभुः भूतहृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानाम् परमागतिः अयः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविराम्नेता प्रधानपुरुषेश्वरः नारसिंहवपुश्रीपान् केशवः पुरुषोत्तमः सर्वः शर्वशिवस्थानुर्भूतादरमिधिरौ ययः सम्भवो भावनो भरत प्रभव प्रभुरीश्वरः स्वयम्भूशम्भुरादित्यः पुष्कराक्षोमः अनाधिनिधनुता विधाता धातुरुत्तमः अप्रमेयो हृषि केशः पद्मनाभोमरप्रभुः विश्वकर्मा मनुस्तुष्टस्तविष्टस्तविरो ध्रुवः शाश्वतः कृष्णो रोहिताक्षप्रदर्शनः प्रभूतस्त्रिककुब्धा मा पवित्रं मङ्गळं परम् ईशानाण प्राणोजेष्रेष्ठ प्रजापति्यको भूगर भो, भो माधव मधुसूदन विक्रमी धन्वी मेधावी विक्रम क्रम अमो दुराधर्श कृत सुरेश सुशरण शरमा विश्वरेता प्रजाव अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धस्सिद्धिः सर्वातिरच्युतः विशाकपिरमीयात्मा सर्वयोगविनिःसृतः वसरो वसुमनाः सत्यः समात्मा संहितः समः अमोघः पुण्डली काक्षो विषकर्म वृषाकृतिः रुद्रो बहुषिरा भद्रुर्विश्वयो निःश्रुचिश्रवा अमृत शाश्वत स्थानर वरारोहो महातपाह सर्वग सर्वविद्धानर विश्वक्षेनोदनार्थनह वेदो वेदविरंगो गोवेरांगो वेदवित्कविहि लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष चतुरात्मा चतुर्यो ह चतुरद्रमष्टर राजष्णरभोजनं भोक्तासु विश्वनर हिष्ण, जगदादितः अनभोविद्यो तेता विश्वयो न उपेन्द्रो वा मनप्राब्धरमो वृृतिरूर्दितः संग्रह सर्वोधृतात्मा नियमो यमः तेत्यो वैत्यस दायोगी वीरह माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धर महावीर्यो महाशक्करमहात्युतिः अनर्देशवपुश्रीमानमीयात्मा महादृधुक महेश्वासो महीभरता श्रीनिवासस्सताङ्गतिः अनिरुद्धः सदानन्दो गोविन्दो गोविदागतिः नोऽहंसुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभप्रजापतिः अमृत्युः सर्वधृक्सिंहः सन्धाता सन्धिमा स्थिरः अदोर्मणः शास्तावशुतात्मासुरार्यः गुरुर्गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो निमिष अग्रणी ग्रामणी श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षःसहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहः संवरत को वह्निरणिरोधरणीधरः सुप्रसाद प्रसन्ना विश्व विश्व विभु सत्कता सत्त साधु रज नर नारायणो नर असंख्येय प्रमीयात्मा विशिष्ट शिष्ट कृत्ति सिद्धारत सिद्ध संकल्प सिद्धि सिद्धि साधन वृषा ही वृषभो विष्णु वृषपर्वा वृषोदर वरधनो वरधमानश्च विविक्तश्रुतिसागरः श्रुतिसागरः सुभुजो धृधरो वसुतो महेन्द्रो वसुधो वसुः नैकरूपो बृहतृपशिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुरभास्करत्युतिः अमृतां शूद्भवो भानुशशबिन्दुः सुरेश्वरः ओषधं दगतः सेतुः सत्यधर्मपराक्रमः भूतभूयभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामपृदः प्रभुः युगादिकृद्युगावरतो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रति तनन्तजित इष्टो नहुषो वृषः क्रोधः क्रोधकृत्करता विश्ववाहृ महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः

महरतिरुद्धो वृद्धात्मा महाक्षोगरुडध्वजः अतुलशरभो भीमः समयज्ञो हविरहरिः सर्वलक्षणलक्षण्यो लक्ष्मीवाच मितिञ्जयः मार्गो हेतुरदामोदरः महीधरो महाभागो वेगवानमिताशनः उद्भवक्षोभणो देव श्रीकरभः परमेश्वरः करणं कारणं करता विकरतागहनो गुहः व्यवस्था, व्यवस्थान संस्थान न संस्था, न स्थान, न दोष वहाँ परार्थ, परमस्पर्श, तुष्टस्पर्श, उपेक्षण वी रामो विरामो विरजो मार्गोनीयोशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणतः प्रणवः पृथुः हिरण्यगरभश्रत्रुघ्नो व्याप्तो वायुरथुक्षजः चतुस्सुदर्शनः कालः परमेष्ठीपरिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानुप्रमाणं वीतमुयम् महाकोशो महाभोगो महाधनः अनर्विण्णस्तविष्ठो भूधर्मयोपो महामखः नक्षत्रनेमिरनक्षत्री क्षमक्षामः यज्ञो महेत्यश्च कुतुस्सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुवृतस्वमुखस्सूक्ष्मस्वघोषस्सुखस्वहृत मनोहरोचितक्रोधो तोधो वीरबाहुरविधारणः स्वापनस्वशो व्यापीनैकात्मा नैककर्मकृत वत्सरो वत्सरो धर्म धर्म धर्मे सदसक्षर क्षर अविज्ञाता सहस्रां शुरक्षण गभस्तिने सत्स्त सिंह भूत महेशर आदिदेव महादेव देशो देवृत्कु उत्तर गोपतृगोता ज्ञानगम्य पुरातन शरीर भूतभृदोक्तकपींद्रो भूरी दक्षिण सोम भूमृतपोम पुरुजपुर विनयो जय सत्य संधोदाशारहस तता प्रतिहीतीवो विनयता साक्षी मुकुंदोमितविक्रमह अंभो निधिरनन्तात्मा महोदधिशयोंतकह अजो महाहस्वा भव्योदिरा मित्र प्रमोदनह आनन्दो नन्द नन्द सत्य धर्मাত্র महर्षि कपिलाचार्य कृतज्ञो मे त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत क्रता महावराहो गोविन्दश्रुषेणः कनकाङ्गली गुह्यो गो गभीरोगह नो गुप्तश्चक्रगदाधरः वेधः स्वाङ्गोचितः कृष्णो दृढः शङ्करषणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो द्योतिरादित्यस्य सहिष्णुरगतिसत्तमःणो द्रविणः प्रदः दिवस्प्रक्सर्वदृग् सो वाचस्पतिरयो निजः त्रिसा मासामखः सामनर्वाणम् भेषजं भिशक संन्यासकृच्छमः शान्तो निष्ठा शान्तः परायणम् शुभाङ्गः शान्तितकुमुदः कुवलेशयः पोहितो गोपतर गोपतर शफाक्षो रिशप्रिया हा अनिवर्ती निवर्तात्मा संक्षेपता क्षेम अक्रत्तिवा हा श्रीवत्सवत्सा श्रीवास श्रीपतश्री मतांवरा हा श्रीधर्श्री श्री निवास श्री निधिश्री विभावना हा श्रीधर्श्री करश्री सक्ष संगश तानन्दो नन्दर ोत्र गणेशवरः विदित आत्मविरेयात्मा सदकीर्तिसिन्न संशयः उदीरण भूषयो भूषणो भूतर विशोक शोकनाशनः अर्थिसमानर्चित कुंभो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरत प्रत्युन्नो अमित कालने कादनीमिनिः वीरशौरिशूरिजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामीकान्तकृतागमः अनिर्देश्यवपरविष्णुरवीरोऽनन्दोधनन्दयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्मब्रह्मविवरधनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा मुहोरगः महाकृतुर्महायज्वा महायज्ञो महाहविः तव एव स्तवप्रियः पूर्णः पूरयिता पुण्यं पुण्यकीर्तनामयः मनोजवस्तिर्थकरो वसुरेता वसुप्रतः वसुप्रतो वासुदेवो वसुर्वसुमनाहविः सद्गते सत्कृतसत्तास अद्भुतसत्परायणः शूरसेनो यजश्रेष्ठ सनिवासस्य यामनः भूतावासो वासव सर्वसुनिदयो नलह दर्पदो तृप्तो धरोधा पराजितः विश्वमूर्तरमहामूर्तरदीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरौ व्यक्तः शतमूर्तिश्शताननः एकोनेकस्य वाक्यः किं तत्पदमनुत्तमं लोकबन्धुरलोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरा विषमशून्य घर्ताशीर अथलस चला हा अमानी मान दो मान्योलो कस्वा मित्रों कथर समेधा मेधा जोसन्य सत्यमिधा धरा धरा हा तेजो विशोधित धरसर वशस्त्रप्रताम ब्रह्म प्रक्रहो निक्रहो वेग्रो निकस्त्रुंगो गदाग्रजा हा चत्रमुर्धिष्ठत्र बहुष चत्रग चत्रविऊहस चत्रगतिही चत्रात्मा चत्रभावस दुर्लभो दुगमो दृको दुरावासो दुरा शुभांगो लोकसारंगस्वतंतुस्तंतुवर्धन इंद्रकर्मातकर्मा कृतागम उद्भवसुंदरसुंदो सुंदर सुंदरत्मनाभस्सुचन अर्को वाच जृंगीतसवर्ण सर्ववागी महाहृदो शराहा महाकर्तव्य महागर्तव्य महाभूतव्य महानिकी yeah. कुमुदह कुंदर कुंदर परजन्य पावनों निराहा अमृताम श्रृंग्रतावपस सर्ववज्ञ सर्ववतों कहा सुरवर yeah. सुरदास सिद्धशत्रुदेश शत्रुता पनाह नेक्रोदो सहस्राक्ष सब्तजहुकस सब्तीधा सप्तवाहन हना हमूरतेरा ना घोचिंदिवा भयक्रत भयना शना हमारे बहुत क्रशस्तोलोग प्राग्वंशो मेरगणों महान अधरतस्वधरतस्वास्यक्राग्वंशो योगी योगी शस्सरवका मधा आश्रम आश्रम अक्षामस सुपरनोम वायुवा हना ह दंडो रुद्रेदो धंडो

अरोद्रः कुण्डलीचक्री विक्रम्योर्जितशासनः शब्दादिवश्शब्दसः शिशिरः शर्वरीकरः अक्रूरः दक्षो दक्षिणक्षमिणां वरः पुण्यश्रवणकीर्तनः उत्तारणस्कृति पुण्योजस्वनाशन वीर रक्षण सतो जीवन पर्यवस्थि अनतूपो नीर्थित मुरभयापह चतरश्लोकभरात्मादिशो व्यादिशो दिशा अनादर भूर्भुव लक्ष्मी सुवीरोचिराद जन नो जनजन्मादर भीमो भीम पदाक्रम आधार निलयोधाता पुष्पाग्रह ऊर्धक सत्ताचाराणद प्रमाणं प्राणनिरयः प्राणभृप्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युचरादिकः भूर्भुवस्वस्तरस्तार सविता प्रपितामहः यज्ञ

धरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमय इति वनमाले गती श्रीमान्नारायणो विष्णो वासुदेवोऽभिरक्षतो श्रीवासदेवो भरक्षतो ॐ नम इति श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीरामनामवरानन ॐ नम इति अच्युतानन्द गोविन्दनामोच्चारणभेष नश्यन्ति सकलारोगात्सत्यं सत्यं वदाम्यहम् अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः அச்சுதாய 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 கோவிந்தாய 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 அச்சுத்தயநவியநுத்தயநவியநுத்தயநவிஜன அச்சுத்தயநவிஜன அச்சுத்தயந

ಅನಂತ್ಯ ನಮ ಗೋವಿಂದಯ ನಮಃ ಅಚ್ಯುತಯ ನಮ ಅನಂತ್ಯ ನಮಃ ಗೋವಿಂದಯ ನಮಃ ಅಚ್ಯುತಯ ನಮ ಅನಂಥ ಗೋವಿಂದಯ ನಮಃ ಅಚ್ಯುತಯ ನಮ ಅನಂಥ ಗೋವಿಂದಯ ನಮಃ ಅಚ್ಯುತಯ ನಮ ಅನಂಥ ಗೋವಿಂದಯ ನಮಃ ಅಚ್ಯುತಯ ನಮ ಅನಂತ್ಯ ನಮಃ ಗೋವಿಂದಾಯ ನಮಃ ಅಚ್ಯುತಯ ನಮಃ ಅನಂತಾಯ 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 ನಮಃ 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 ಗೋವಿಂದಾಯ ಗೋವಿಂದಾಯ ನಮಃ ಗೋವಿಂದಚುತ ನಮಃ ಗೋವಿಂದಯನ ನಮಃ ಅನಂಥ ನಮಃ ಅಚ್ಯುತಯ ನಮಃ ಅನಂಥ ನಮಃ ಅಚುತಯ ನಮಃ ಗೋವಿಂದಯ ನಮಃ Atsuta jana ananta jana Govinda go binda jana maham atsuta jana maham ananta jana maham go binda jana maham atsuta ananta jana Govinda go binda jana ananta jana Govinda go binda jana ananta jana Govinda go binda jana Ananta ya namaha, Govinda ya namaha, Achyuta namaha, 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 Ananta ya namaha, ಗೋವಿಂದ್ಯಚುತ ನಮಃ ಗೋವಿಂದಯನ ನಮಃ ನಮ ನಮಃ ಗೋವಿಂದಯ ನಮಃ ನಮಃ ನಮ ನಮಃ ಗೋವಿಂದಯ ನಮಃ ಅಚ್ಯುತ ನಮಃ ಗೋವಿಂದಯ ನಮಃ ಅಚ್ಯುತಯ ನಮಃ ಅನಂತಾಯ ನಮಃ ಗೋವಿಂದಾಯ ನಮಃ ನಮ ನಮಃ ಅನಂತಾಯ ನಮಃ ಗೋವಿಂದಾಯ ನಮಃ ನಮ ನಮಃ ಅನಂತಾಯ ನಮಃ ಗೋವಿಂದಾಯ ನಮಃ ಅನಂತ್ಯ ನಮಃ ಅನಂತಾಯ ನಮಃ ಗೋವಿಂದಾಯ ನಮಃ ನಮಃ Ananta, janamaha, Govinda janamaha, Achuta janamaha, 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 janamaha Ananta Janamaha Govinda Janamaha Achuta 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 Janamaha अनन्ताय नमः गोविन्दाय नमः श्रीराम जय राम जय जय राम राम श्रीराम जय राम जय जय राम राम श्री राम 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 जय राम जय जय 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 राम संसारसिन्धोरपरञ्चकूलं कृष्णान्धुकूलं भवार्णवस्योत्तरणानुकूलं तमलनीलं धृत हेममालं विश्वस्य मूलं विविधोरुलीलं भुवने भुवनेकपालं भक्तालबालं प्रणमामि बालं

वय पायाचिर नवनीत प्रपेदे नोतृति बत भगवत पश्यत कृपा नमा कृष्णम प्रवुप्तृष्ण स्मरा बालम मन सा सदा भजा दें गुरी हाँ तो खाव दयाव दईतम निपमं पंचमें स्वीयपरयासेसेवा महोत्सव विश्वतीर्थयति तव स्वाध्यायशुश्रूषा कृष्णपूतार तं मुनिं विश्वेशमिष्टदं वन्दे परिराट्चक्रवर्तिनं श्रीकृष्णार्पणमस्तु